गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमो। ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानः शृण्वन्नोतिभिः सीदसादनम्। श्रीमन्महागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती नामवित्रियवतो। श्रीमहासरस्वत्यै नमः। ज्ञानानन्दमयं देवो निर्मलस्फटिकाकृतिं आधारं सर्वविद्यानां हयग्रीवमुपास्महे। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः। गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। गुरवे सर्वलोकानां भिषजे भवरोगिणां सर्वविद्यानां दक्षिणामूर्तये नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। वेदवातुस्य वर्तने पुरोरुस्वस्य बृहतः वेदाये अत्यासाते श्रीवेदपुरुषाय नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। देवीं वाचमजनयं तदेवास्तां विश्वरूपाः पशवो वदन्ति। अयं मुहूर्तः सुमुहूर्तोऽस्तु। एतत्सु मुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यन्त आनुकूल्यता फलसिद्धिरस्तु। यशिवो नाम रूपाभ्यां या देवी सर्वमङ्गला लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः दुर्गणाध्यक्षः फालचन्द्रो गजाननः। षोडशैतानि नामानि यः पठेत् शृणुयादपि। గ్రామే సర్వకార్యేషు విఘ్నస్తస్య న జాయతే. మా భక్తులందరూ రెండు చేతులు పైకెత్తి నమస్కార ముద్ర పెట్టి మనస్సులో ఆ మహాగణపతిని తలుచుకొని నమస్కారం చేయండి. అలాగే అమ్మవారిని, మీ ఇంటి దేవతని, కులదేవతని, వంశదేవతలకు నమస్కారం చేసుకోండి. శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. సర్వమంగళమాంగళ్యే శివే సర్వార్థసాధికే శరణ్యే త్ర్యంబకే దేవి నారాయణ నమోస్తుతే. నారాయణ నమోస్తుతే. ఓం శ్రీ లక్ష్మీనారాయణాభ్యాం నమః. ఉమామహేశ్వరాభ్యాం నమః. వాణీహిరణ్యగర్భాభ్యాం నమః. శశిధరంధరాభ్యాం నమః. వశిష్ఠాభ్యాం నమః. శ్రీ సీతారామాభ్యాం నమః. సర్వేభ్యో బ్రాహ్మణేభ్యో వేదవిద్భ్యో మహాజనేభ్యో నమో నమః. శుభమస్తు. ఆచమ్య ప్రాణానాయమ్య హస్తం ప్రక్షాళ్య ఓం కేశవాయ స్వాహ, ఓం నారాయణాయ స్వాహ, ఓం మాధవాయ స్వాహ, ఓం గోవిందాయ నమః, విష్ణవే నమః, మధుసూదనాయ నమః, త్రివిక్రమాయ నమః, వామనాయ నమః, శ్రీధరాయ నమః, ఋషికేశాయ నమః, పద్మనాభాయ నమః, దామోదరాయ నమః, సంకర్షణాయ నమః, వాసుదేవాయ నమః, ప్రద్యుమ్నాయ నమః, అనిరుద్ధాయ నమః, పురుషోత్తమాయ నమః, అధోక్షరాయ నమః, నరసింహాయ నమః, అచ్యుతాయ నమః, జనార్దనాయ నమః, వేంద్రాయ నమః, హరయే నమః, శ్రీకృష్ణాయ నమః, శ్రీకృష్ణ పరబ్రహ్మణే నమో నమః. उत्तिष्ठन्तो भूतपिशाचाः एते भूमिधारकाः एतेषां विरोधेन ब्रह्मकर्म समारभे। आगमार्थं तु देवानां गमनार्थं तु राक्षसाः। सर्पन्तु ये भूता भूमि संस्थिताः। భక్తులందరూ రెండు చేతులతో భూమిని తగిలి భూమాతకు నమస్కారం చేసుకుని 3 మార్లు కళ్ళగద్దుకోండి. పృథివ్యాః మేరో పుష్పరుషిః కూర్మో దేవత సుతలం ఛందః ఆసనే వినియోగః అనంతాసనాయ నమః. ప్రణవస్య పరబ్రహ్మ రుచిః పరమాత్మా దేవత దేవీ గాయత్రీ ఛందః ప్రాణాయామే వినియోగః. భక్తులందరూ కుడి చేత్తో ముక్కు చివరన పట్టుకోండి. ఎడమ చేయిని కుడి చేయి మోచేయి కింద ఉంచి వెన్నెముక నిటారుగా పెట్టి కూర్చోండి. 5 మార్లు ఓంకారాన్ని మనస్సులో తలుచుకుంటూ ప్రాణాయామం చేయండి అందరూ కూడాను. ఓం భూః ఓం భువః ఓం సువః ఓం మహః ఓం జనః ఓం తపః ఓం సత్యం యో దేవస్సవిదాస్మాకం ధియో ధర్మాదిగోచరా ప్రేరయేత్తస్య యద్భర్గస్తత్వరేణ్యముపాస్మహే. బ్రహ్మభూర్భువస్సువరో. అందరూ మమ అనుకుని శిరస్సు వంచి నమస్కారం చేసుకోండి స్ఫటికలింగేశ్వరుడికి, కోటిలింగేశ్వర స్వామికి. మమ యజమాన సమస్త ఉపాదుర్దక్షయద్వార శ్రీ పరమేశ్వర స్ఫటికలింగేశ్వర దేవతా ఉద్దిశ్య ప్రీత్యర్థం. శుభే శోభనే ముహూర్తే శ్రీ మహావిష్ణోరాజ్ఞయా ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయ పరార్ధే శ్వేతవరాహ కల్పే వైవస్వత మన్వంతరే కలియుగే ప్రథమ పాదే జంబూద్వీపే భరతవర్షే భరతఖండే మేరోః దక్షిణ దిగ్భాగే శ్రీశైలస్య వాయువ్య ప్రదేశే కృష్ణా గోదావర్యోః మధ్య ప్రదేశే అస్మిన్ కోటి దీపోత్సవ మహాయజ్ఞ ప్రాంగణే కోటిలింగేశ్వర స్వామి దేవత స్ఫటికలింగేశ్వర స్వామి దేవత దివ్య చరణ సన్నిధో అస్మిన్ వర్తమాన వ్యవహారిక చాంద్రమానేన ప్రభవా షష్ఠీ సంవత్సరాణాం మధ్యే విశేషతః క్రోధినామ సంవత్సరే దక్షిణాయనే శరదృతౌ కార్తీక మాసే శుక్లపక్షే అష్టమ్యాం స్థిరవాసరే శుభవాసరే శ్రవణ నక్షత్రే శుభయోగే శుభకరణ ఏవం గుణ విశేష విశిష్టాయాం అస్యాం శుభతిథో లోక కళ్యాణార్థం పరమేశ్వర ప్రీత్యర్థం విశేషమైన కార్తీక మాసం, అందున శ్రవణ నక్షత్రం, అందున గోపాష్టమి అని అష్టమి శనివారం కార్తీక మాసం వేళ ఏ జన్మ పుణ్యమో కాశీ నుంచి కాశీ విశ్వనాథుడే స్ఫటికలింగేశ్వరుడిగా మనకి దర్శనమిస్తున్నారు. ఆ స్ఫటికలింగేశ్వరుడికి అష్టోత్తర శత శంఖములతో పరిమళ ద్రవ్యాలతో అభిషేకం జరగబోతోంది. తత్సంకల్పం జరుగుతోంది. ఆ సంకల్పంలో మీరందరూ భక్తులందరూ భక్తకోటందరూ స్వయంగా ఈ ఆరాధన చేసినట్టుగా మీ అందరి సంకల్పం జరుగుతోంది. ఒక్కసారి రెండు చేతులు పైకెత్తి నమస్కార ముద్ర పెట్టి మనస్సులో మీ గోత్రాన్ని ఒక్కసారి స్మరణ చేసుకోండమ్మా. గోత్రోద్భవస్య, ఇంటి పేరును తలుచుకోండి, సర్నేమ్ వంశం పేరును తలుచుకోండి. వంశోద్భవస్య, పురుషులైతే మీ పేరు, మహిళలు వివాహమైనటువంటి మహిళలైతే మీ భర్త పేరును స్మరణ చేసుకోండి, పిల్లలైతే నాన్నగారి పేరు. నామధేయస్య, ధర్మపత్ని భార్య పేరు స్మరణ చేసుకోండి. ధర్మపత్ని సమేతస్య, మీ సంతానం పిల్లల పేర్లను ఒక్కసారి తలుచుకోండి. కుమారస్య కుమార్యాః, మీ పైన పెద్దవాళ్ళు సజీవంగా ఉంటే వాళ్ళని కూడా ఒక్కసారి తలుచుకోండి. మమ సహకుటుంబం అనుకోండి. సహకుటుంబానాం అస్మిన్ దేశే భారతదేశే అస్మిన్ రాష్ట్రే అస్మిన్ పట్టణే స్థితానాం సర్వేషాం భక్తజనానాం నానా గోత్రానాం నానా నామధేయానాం సహకుటుంబానాం లోక కళ్యాణార్థం సంకల్పం జరుగుతోంది. అందరూ సంకల్పాన్ని చెప్పండి. ముక్త కంఠంతో ఆ పరమేశ్వరుడికి వినిపించేంత విధంగా భక్తితో గట్టిగా చెప్పండి. రెండు చేతులు పైకెత్తి నమస్కార ముద్ర పెట్టి అందరూ చెప్పండి. ఓం మమ అస్మాకం సహ కుటుంబానాం క్షేమ స్థైర్య ధైర్య విజయ అభయ ఆయుః ఆరోగ్య ఐశ్వర్య అభివృద్ధి సిద్ధ్యర్థం ధర్మార్థ కామమోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం అఖండ ధనధాన్య వస్తువాహన పుత్రపౌత్ర అష్టైశ్వర్య ప్రాప్త్యర్థం సంపూర్ణ శరీర ఆరోగ్యత సిద్ధ్యర్థం సర్వ అపమృత్యు పీడా పరిహారార్థం మహామృత్యుంజయ ప్రసాదేన దీర్ఘ సంపూర్ణ ఆయుష్యాభి వృద్ధ్యర్థం పరమేశ్వర కోటిలింగేశ్వర స్ఫటికలింగేశ్వర సంపూర్ణ అనుగ్రహ ప్రసాద సిద్ధ్యర్థం కార్తీక మాస గోపాష్టమి స్థిరవాసర శుభ సమయే యథాశక్తి స్ఫటికలింగేశ్వర। स्फटिकलिंगेश्वर रुद्राभिषेक पुष्पार्चनम अहं करिष्ये। శిరస్సు వంచి నమస్కారం చేసుకోండి। బోలా శంకర భగవానికి తదంక కలశారాధనం కరిష్యే కలశే సమగే విష్ణు కంఠే రుద్ర సమాశ్రితః కుక్షోసాగర సర్వే సప్తద్వీపా వసుంధర సైదా సర్వే కలశాంబు సమాశ్రితాః అత్ర తిష్టతు గాయత్రీ శాంతి పుష్టికరీ తథా ఆయాంతదేవ పూజార్థం ధృతక్షయ కారకాః కలశోపరి హస్తం నిధాయ ఆ కలశేషు ధావతి పవిత్రే పరిశిచ్యతే सर्वं विश्वभूतानि अपः प्राणावापः पशवापो नमामो मृतमापः सम्राडापो विराडापः स्वराडापः चन्द्रागुष्यापो यजोगुष्यापः सत्यमापः सर्वा देवताः भूर्भुवः स्वरापो गंगे च यमुने कृष्णे गोदावरी सरस्वती आयान्तदैव पूजार्थं दुर्दक्षय कारकाः कलशोदकेन पूजाद्रव्याणि अभिषेकद्रव्याणि सम्प्रोक्ष्य देवं सम्प्रोक्ष्य आत्मानं च सम्प्रोक्ष्य పుష్పాక్షతాన్ గృహీత్వా ధ్యానం మునుముందుగా ఆదౌ పూజ్యో గణాధిపః అంటూ ఆ మహాగణాధిపతిని ఒక్కసారి ప్రార్థన చేద్దాం। ఏ జన్మ పుణ్యమో ఈ మహాద్భుతమైన మహాయాగం మనం ప్రత్యక్షంగా పాల్గొని పరోక్షంగా కూడా భక్తి టీవీ వీక్షణ చేస్తున్న భక్తకోటందరికీ కూడా ఆ పరమేశ్వరుడు అనుగ్రహం, శివుడాజ్ఞ లేనిదే ఏదీ జరగదట। శివ సంకల్పంగా మన చేత ఈ యొక్క మహాద్భుత కార్యక్రమం, పవిత్రమైన పుణ్యప్రదమైన కార్యక్రమం జరుగుతోంది। నిర్విఘ్నంగా దిగ్విజయంగా జరగాలని మహాగణపతిని ఒక్కసారి ప్రార్థన చేసుకోండి చేతులు జోడించి। ఓం గణానాన్త్వా గణపతిగుం హవామహే కవిం కవీనాముపమశ్రవస్తమో విఘ్నేశ్వరతి మార్తాండ చంద్రేంద్రోపేంద్రవందిత నమో గణపతే తుభ్యం బ్రహ్మణాం బ్రహ్మణస్పదే గజాననం భూతగణాదిసేవితం కపిత్థ జంభో బలసార భక్షితో ఉమాసుతం శోక వినాశకారకం నమామి విఘ్నేశ్వర పాదపంకజం శ్రీమన్మహాగణాధిపతయే నమః। పాదారవిందయోః ప్రార్థనాపూర్వక నమస్కారాం సమర్పయామి। మహాగణాధిపతయే నమః। సుప్రియతో సుప్రసన్నో వరదో భవతో ఉత్తరే శుభకర్మణ్య విఘ్నమస్త్వితి భవంతో బ్రువంతో ఉత్తరే శుభకర్మణ్య విఘ్నమస్తు। పుష్పాక్షతాన్ గృహీత్వా ధ్యానం రెండు చేతులు పైకెత్తి స్ఫటికలింగేశ్వరుడు మీ అందరికీ దర్శనమిస్తున్నారు। ఆ పరమేశ్వరుణ్ణి ఒక్కసారి ధ్యానం చేసుకుందాం। ప్రతి ఒక్కరూ కైలాసగిరులు కైలాస కొండలు దిగి వచ్చినట్టుగా ఉండాలి। రెండు చేతులు పైకెత్తి నమస్కార ముద్ర పెట్టి ముక్త కంఠంతో, కంఠం దాచుకోకుండా గట్టిగా ఆ పరమేశ్వరుడి యొక్క స్మరణని మనం చెబుదాం। అందరూ చెప్పండి ఓం నమస్తే నమస్తే దేవదేవేశ దేవదేవేశ నమస్తే నమస్తే పరమేశ్వర పరమేశ్వర నమస్తే నమస్తే వృషభారూఢ వృషభారూఢ నకారాయ నకారాయ నమో నమః నమో నమః నమో నమః నమో నమః మహాదేవం మహాదేవం మహాత్మానం మహాత్మానం మహాపాతక మహాపాతక నాశనం నాశనం మహాపాపహరం వందే మహాపాపహరం వందే మకారాయ నమో నమః మకారాయ నమో నమః మకారాయ నమో నమః మకారాయ నమో నమః। బోలా శంకర భగవానికి ఓం శివం శాంతం జగన్నాథం లోకానుగ్రహకారణం శివమేకం పరం వందే శికారాయ నమో నమః। వాహనం వృషభోయస్య వాసుకి కంఠభూషణం వామే శక్తిధరం వందే వకారాయ నమో నమః। యత్ర కుత్ర సందేవం సర్వం వ్యాపనమీశ్వరం యల్లింగం పూజయే నిత్యం యకారాయ నమో నమః। శ్రీ స్ఫటికలింగేశ్వర స్వామినే నమః। ఓం బోలా శంకర స్వామినే నమః। ధ్యాయామి సద్యో జాతం ప్రపద్యామిత్యావాహనం సమర్పయామి। సద్యో జాతాయ why నమో నమః ఇత్యాసనం సమర్పయామి। భవే భవేనా ఇతి పాద్యం సమర్పయామి। భవే భవస్వమాప్త్యర్ఘ్యం సమర్పయామి। భవోద్భవాయ నమః ఇత్యాచమనీయం సమర్పయామి। వామదేవాయ నమః ఇతి స్నానం। బోలా శంకర భగవానికి కోటి గొంతులు ఒక్కటై గట్టిగా శివుడి యొక్క ఢమరుక శబ్దంలాగా రావాలి। గట్టిగా చెప్పండి బోలా శంకర భగవానికి, స్ఫటికలింగేశ్వర భగవానికి. ఆ స్ఫటికలింగేశ్వరుడికి అభిషేకం జరుగుతూ ఉంటుంది. కనులారా తిలకిస్తూ అభిషేకం మీరందరే స్వహస్తాలతో మీరు చేసినట్టుగా భావిస్తూ ఓం నమః శివాయ అంటూ అభిషేకాన్ని తిలకిస్తూ ఉండండి. అభిషేకం ప్రారంభమవుతోంది. ఓం నమో భగవతే రుద్రాయ. ఓం నమస్తే రుద్రమన్యవౌతో దైశవే నమః. నమస్తే అస్తు ధన్వనే బాహుభ్యాముతతే నమః. యా తైషు శివతమా శివం బభూవతే ధనుః. శివా శరవ్యా యా తవ తయా నో రుద్రమృడయా. యా తే రుద్ర శివా తనోరఘోరా పాపకాశిని. తయా నస్తనువాశంతమయా గిరిశంతాభిజాకశీః. యామిషం గిరిశంతహస్తే బిభర్షస్తవే. శివాంగిరిత్రదాం కురు మాహి గుంసీః పురుషం జగత్. శివేన వచసా త్వా గిరిశాచ్ఛావదామసి. యథా నః సర్వమిద్యగలయక్ష్మగుం సుమనా అసద్. అధ్యవోచదభివక్తా ప్రథమో దేవ్యాభిషక్. అహీగుశ్చ సర్వాన్ జంభయన్ సర్వాస్తయాతు ధాన్యః. అసోయస్తామ్రో అరుణోదపభృస్సు మంగళః. ये चेमागुं रुद्राभितो निक्षुश्रिदा सहस्रजो वै असव्यो वसर्पति नीलग्रीवो विलोहितः. उदैनं गोपादृशन्नदृशन्नुदहार्यः. उदैनं विश्वा भूतानि सदृष्टो मृडयातिनः. नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे. अथो ये अस्य सत्त्वानोऽहं तेभ्यो करन्नमः. प्रमुञ्च धन्वनस्तुभयोरार्त्र्योर्ज्याम्. याश्च देहस्तैषवः पराता भगवो वपा. अवतत्य धनुस्त्वगुं सहस्राक्षशते सुधे. निशीर्य शल्यानां मुखा शिवो नः सुमना भव. विद्यन्धरः कपर्दिनो विशल्यो बाणवागुं उता. अनेशन्नस्येषव आभुरस्य निशङ्गतिः. या ते हेतर्मेढुष्टमहस्ते बभूवते धनुः. तयास्मान् विश्वतस्मयक्ष्मया परिभुजा. नमस्ते अस्वायुधाय नातताय धुष्णवे. उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने. परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः. अथो ये सिद्धिस्तवारे अस्मन्निधेहितम्. नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः. नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय द्विजे पतये नमो नमो बभ्रशाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्ये जगतां पतये नमो नमो रुद्राय तथाविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वानिराय यक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृतायोषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्नीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः. नमः सहमानाय व्याधिना व्याधिनीनां पतये नमो नमः ककुभाय निषिङ्गिने स्तेनानां पतये नमो नमो निषिङ्गिनाय पतये नमो नमो वञ्चते परिवञ्चते स्नायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः स्मृताभिभ्यो निघागुं सद्भ्यो मुष्यतां पतये नमो नमो शिवभ्यो रक्तञ्चरद्भ्यः प्रवृतानां पतये नमो नमो श्रीशिने गिरिचराय कुलुञ्चानां पतये नमो नमः शिवभ्यो धन्वाभिभ्यश्च वो नमो नमः तन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयुष्यद्भ्यो विषयद्भ्यश्च वो नमो नमो स्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः. नमः व्याधिनेभ्यो विध्यन्तेभ्यश्च वो नमो नमो गणाभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो। सेनापतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः संग्रहीतृभ्यश्च वो नमो नमः सक्षभ्योऽर्धकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुण्यिष्टेभ्यो निशारेभ्यश्च वो नमो नमः शिशुभ्यो धन्वकृभ्यश्च वो नमो नमो मृगेभ्यः शनिभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमः। नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीगन्धाय च नमः कपर्दिने च व्युत्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मेढष्टमाय जयशुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवर्धने च नमो अग्र्याय च नमः आशवे चाजिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्व्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च पौर्व्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुसेनाय च आशुरथाय च नमः शूराय च वभिन्दते च नमो वर्मिणे च वरूतिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हरण्याय च नमो धृष्णवे च प्रवृषाय च नमो दूताय च प्रहिताय च नमो नमस्तीक्ष्णे सवे च युधिने च नमः स्वायुधाय च धर्मणे च नमः श्रुत्याय च पथ्याय च काट्याय च नीप्याय च नमः सूत्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्र्याय च दप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च हरों हर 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 नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः शिष्याय च हेर्याय च नमः सिगत्याय च प्रवाह्याय च नमः हिरण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षेनाय च नमः कवर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च नमः परेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः ऊर्म्याय च सूर्म्याय च नमः पर्ण्याय च वर्णशर्याय च नमो मकरमाणाय च विघ्नते च नमः अखिलते च प्रखिलते च नमो वक्किरिकेभ्यो देवानागुणयेभ्यो नमो विक्षेणकेभ्यो नमो विचिन्वत्केभ्यो नमः निरहतेभ्यो नमः मीवत्केभ्यः द्रापेऽन्धदस्पदे दरिद्रण्णीललोहिता येषां पुरुषाणामेषां पशूनां मा भेर्मा रोमो येषां किञ्चनाममद या ते रुद्रशिवा तनो शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे हिमागो रुद्राय अवसेकवर्तिने श्रीद्वीराय प्रभरामहे मतिम् यथा न शमदद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्नाद्रं मृडानोद्रोतनोमयस्पदे क्षेद्वीराय वसावधेमते यच्छन्दयोश्चमनाय देवदानदस्यामवद्रप्रणीतो मानो महान्तमधुमानोर्भगं मानोक्षन्तमधुमानोक्षितम् मानोवदीर्पितरं मोदमातरं प्रियामानः सर्वोर्द्रीरिषः मानस्तोकेतन येमानाय शिमानो गोष्मानो श्रीश्रीरिषः वीरान्मानोर्द्रभावितोवदीरविश्वं गौरवसा विधेमते आरात्ये गोघ्नगोरिषिणे श्रीद्वीराय सुन्दमस्मेते अस्तु रक्षाचनोऽधिदेवपुरुषाय रक्षमय च विवरः सहस्राणि भूम्याम्। तेषां सहस्रयोजने धर्मादिमसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवाति नीलग्रीवा श्रीकण्ठा सर्वादाक्षमाचराः नीलग्रीवा श्रीकण्ठा दिवगं रुद्रावश्राः नीलग्रीवा विलोहिताः ये भूतानामधिपतयोऽधिकादः कवर्दिनः ये अन्येषु विद्यन्ति पात्रेषु जनान् ये वधामदर्शये वधायोजिताः ये तीर्थानि प्रत्यन्त सुखावन्तो निषिङ्गिनः य एतावन्तश्च तेषां सहस्रयोजने धर्माधर्मसि नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिव्ये सावन्नं वातो दश प्राचीतश दक्षिणानय प्रतीचीतशोदीचीतशोर्ध्वास्तेभ्यो नमस्ते नो विस्मोयश्च नोद्वेषं बोधं भेदामि त्र्यम्बकं रामहे सुगन्धिं पुष्टिवर्धनम् उर्वार्कवन्दना मृत्योनुक्षीयमामृतात् यो रुद्रो अग्नो योऽप्स्योषधि यो रुद्रो विश्वा रुद्राय नमोऽस्तु। एते सहस्रमयितं भाषा मृत्योमर्त्याय हन्तवे तान् यज्ञस्य माया सर्वान् वैरामहे मृत्यवे स्वाहा मृत्यवे स्वाहा। प्राणानां ग्रन्थिरुद्रो मा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विश्ववे मृत्युर्मे पाहि सदाशिवोम्। ॐ अग्नाविष्णो सजोषसे मा वर्धन्तु वाङ्गिरः द्युम्नैर्वाडे विरागतं वादश्च मे प्रसवश्च मे प्रेतिश्च मे प्रतिदिश्च मे धीतिश्च मे कृतिश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे दृश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे ज्ञानश्च मे दृश्च मे दिश्च माधीतश्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे रक्षश्च मे बलं च मोजश्च मे सहश्च मायुश्च मे चराच मे आत्मा च मे तनोश्च मे शर्म च मे वर्म च मे अङ्गानि च मे स्थानं च मे पुरोगुंश्च च मे शरीराणि च मे ज्येष्ठं च माधिपत्यं च मे मन्यश्च मे भामश्च मे मश्च मे भश्च मे जेमा च मे महिमा च मे परिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राभूया च मे वृद्धं च मे वृद्धिश्च मे सत्यं मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे दुषिश्च मे क्रीडा च मे मोदश्च मे जातं च जनिष्यमानं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे भूतं च मे भविष्यच्च मे सुखं च मे सुपथं च मरुद्धं च मरुद्धिश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे शं च मे मयश्च मे प्रियं च मे कामश्च मे सोऽसश्च मे भद्रं च मे श्रेयश्च मे वशश्च मे हश्च मे भरश्च मे द्रविणं च मे यन्ता च मे मे क्षेमश्च मे तुदिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे सीरं च मे लयश्च मूर्तं च मे वृतं च मे यक्षं च मे नामय च मे देवादुश्च मे त्वं च मे नवित्रं च मे भयं च मे सुखं च मे शयनं च मे सूषा च मे सुदिनं च मे। ॐ एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशश्च मे त्रयस्त्रिंशश्च मे चतुस्त्रिंशश्च मे षोडश मे द्वादश मे षोडश मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशश्च मे षट्त्रिंशश्च मे चत्वारिंशश्च मे चतुश्चत्वारिंशश्च मे वाजश्च प्रसवश्च अभिजश्च क्रतुश्च सुवश्च मूर्धा जव्यस्यश्चान्त्यायनश्च भुवनश्च भुवनश्चाधिपतिश्च मनुष्येभ्यस्तमा देवावन्तु शोभायै पितरो नमदन्तु। ॐ शान्ति शान्ति शान्तिः। हर नमः पार्वतीपतये हर हर महादेव। बोला शंकर भगवान की। పరమేశ్వరుడికి శిరస్సు వంచి నమస్కారం చేసుకోండి. వామదేవాయ నమః స్నానం సమర్పయామి. జ్యేష్ఠాయ నమః వస్త్రార్ధమక్షదాం సమర్పయామి. శ్రేష్ఠాయ నమః ఉపవీతార్ధమక్షదాం సమర్పయామి. కాలాయ నమః దివ్యబలగంధాన్ ధారయామి. కలవికరణాయ నమః పుష్పధవలాక్షదాన్ పూజయామి. బలవికరణాయ నమః బిల్వదలం పూజయామి. కాశీ క్షేత్ర నివాసం చ కాలభైరవ దర్శనం ప్రయాగే మాధవం దృష్ట్వా ఏకబిల్వం శివార్పణం. దర్శనం బిల్వవృక్షశ్చ స్పర్శనం పాపనాశనం అఘోర పాప సంహారం ఏకబిల్వం శివార్పణం.